श्रीलक्ष्मीहृदयस्तोत्रम्। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं शारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी, माशीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना, सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश। प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्, भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं। काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोष्पति प्रोक्तं लक्ष्मीहृदयमुत्तमं। तोलौ स्नात्वा तु कावेर्यां जपे श्रीवृक्षसन्निधौ। तोलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन्, जपे तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं, मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं, ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ति मुकुन्दं, लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् एवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं शारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी, माशीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना, सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश। प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्, भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं। काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोष्पति प्रोक्तं लक्ष्मीहृदयमुत्तमं। तोलौ स्नात्वा तु कावेर्यां जपे श्रीवृक्षसन्निधौ। तोलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन्, जपे तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं, मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं, ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ति मुकुन्दं, लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान्। येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं शारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश। प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं। काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोष्पति प्रोक्तं लक्ष्मीहृदयमुत्तमं। तोलौ स्नात्वा तु कावेर्यां जपे श्रीवृक्षसन्निधौ। तोलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन्। जपे तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं। ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ति मुकुन्दं। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं शारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश। प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं। काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोष्पति प्रोक्तं लक्ष्मीहृदयमुत्तमं। तोलौ स्नात्वा तु कावेर्यां जपे श्रीवृक्षसन्निधौ। तोलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन्। जपे तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं। ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ति मुकुन्दं। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं शारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश। प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं। काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोष्पति प्रोक्तं लक्ष्मीहृदयमुत्तमं। तोलौ स्नात्वा तु कावेर्यां जपे श्रीवृक्षसन्निधौ। तोलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन्। जपे तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं। ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ति मुकुन्दं। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं शारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश। प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं। काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोष्पति प्रोक्तं लक्ष्मीहृदयमुत्तमं। तोलौ स्नात्वा तु कावेर्यां जपे श्रीवृक्षसन्निधौ। तोलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन्। जपे तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं। ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ति मुकुन्दं। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं शारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश। प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं। काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोष्पति प्रोक्तं लक्ष्मीहृदयमुत्तमं। तोलौ स्नात्वा तु कावेर्यां जपे श्रीवृक्षसन्निधौ। तोलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन्। जपे तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं। ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ति मुकुन्दं। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं शारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश। प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं। काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोष्पति प्रोक्तं लक्ष्मीहृदयमुत्तमं। तोलौ स्नात्वा तु कावेर्यां जपे श्रीवृक्षसन्निधौ। तोलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन्। जपे तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं। ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः। ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ति मुकुन्दं। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं शारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश। प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं। काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोष्पति प्रोक्तं लक्ष्मीहृदयमुत्तमं। तोलौ स्नात्वा तु कावेर्यां जपे श्रीवृक्षसन्निधौ। तोलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन्। जपे तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं। ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ति मुकुन्दं। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं शारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी माशीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश। प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं। काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोष्पति प्रोक्तं लक्ष्मीहृदयमुत्तमं। तोलौ स्नात्वा तु कावेर्यां जपे श्रीवृक्षसन्निधौ। तोलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन्। जपे तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं। ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः। नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ति मुकुन्दं। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् एवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं शारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी, माशीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना, सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश। प्रातः शुद्धतराः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं। काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोष्पति प्रोक्तं लक्ष्मीहृदयमुत्तमं। तोलौ स्नात्वा तु कावेर्यां जपे श्रीवृक्षसन्निधौ। तोलौ सह्योद्भवा तीर्थे श्रीरङ्गे स्नानमाचरन्। जपे तत्कमलास्तोत्रं सर्वान् कामान् अवाप्नुयात्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं। ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः। नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ति मुकुन्दं। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् एवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। लक्ष्मीहृदयस्तोत्रं श्रीलक्ष्म्यार्पणमस्तु। ॐ श्रीलक्ष्म्यै नमः।